चतुरस्रमण्डलं कृतवां तदुपरि नैवेद्यपात्रं निधायो गायत्री मन्त्रेण पात्रान् प्रोक्षयेतो धेनवाः अमृते कृत्यो सत्यन्दवरदेन परिषिञ्चामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोदवर्तनार्थे चन्दनं समर्पयामि। तथा च मङ्गलनीराञ्जनदीपं दर्शयामि।